प्रियमित्राणि नमस्कारः। अष्टमकक्ष्यायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं तृतीयपाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति भगवदज्जुकम्। अधुना अस्य पाठस्य विवरणं कुर्मः। इदं नाट्यांशं पश्यन्तु। वैद्यः कुत्र सा चेटी, एषा खलु अज्जुका न तावत् सत्त्वस्थिता। वैद्यः अरे इयं सर्पेण दष्टा चेटी, कथमार्यो जानाति। अधुना अस्य नाट्यांशस्य शब्दार्थान् अवगच्छामः। कुत्र इति अव्ययपदं कस्मिन् स्थाने इत्यर्थं बोधयति। सा इत्यत्र तद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वसन्तसेना। एषा इत्यत्र एतद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। असौ इत्यर्थः। खलु इति निश्चयार्थबोधकम् अव्ययपदं वर्तते। अज्जुका इत्यत्र अज्जुका इति आकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् सम्माननीया महिला। सत्त्वस्थिता इत्यत्र सत्त्वस्थिता इति आकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम्। प्राणेषु स्थिता अथवा जीविता इत्यर्थः। अरे इति आश्चर्यसूचकम् अव्ययपदम्। इयम् इत्यत्र इदम् इति मकारान्त सर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। एषा इत्यर्थः, अर्थात् वसन्तसेना। सर्पेण इत्यत्र सर्प इति अकारान्त पुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। भुजङ्गेन इत्यर्थः। दष्टा इति पदे दंशधातुः कृता प्रत्ययः अस्ति। दष्टवान् इत्यर्थः। कथमार्यो इत्यत्र कथम् आर्यः इति विभागः। कथम् इति अव्ययपदम्। केन प्रकारेण इत्यर्थः। आर्यः इत्यत्र आर्य इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। श्रेष्ठः जनः इत्यर्थः। जानाति इति क्रियापदे ज्ञाधातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। ज्ञायते अथवा ज्ञानम् अस्ति इत्यर्थः। इदानीम् अस्य नाट्यांशस्य भावं जानीमः। जानाति अर्थात् ज्ञानम् अस्ति। कः जानाति? आर्यः जानाति। आर्यः इति पदं कस्मै प्रयुक्तम्? आर्यः इति पदं वैद्याय प्रयुक्तम्। वैद्यः किं वदति? कुत्र सा इति वैद्यः वदति। सा इति सर्वनामपदं कस्यै प्रयुक्तम्? सा इति सर्वनामपदं वसन्तसेनायै प्रयुक्तम्। का न तावत् सत्त्वस्थिता वर्तते। अज्जुका अर्थात् वसन्तसेना न तावत् सत्त्वस्थिता वर्तते। अस्मिन् संवादे एषा इति पदं कस्यै प्रयुक्तम्? अस्मिन् संवादे एषा इति पदं वसन्तसेनायै प्रयुक्तम्।
आर्यः अर्थात वैद्यः किं जानाति? इयं सर्पेण दष्टा इति आर्यः जानाति। का दष्टा? वसन्तसेना दष्टा। वसन्तसेना केन दष्टा? वसन्तसेना सर्पेण दष्टा। अधुना अग्रिमं नाट्यांशं पश्यामः। वैद्यः वदति, महान्तं विकारं करोतीति विषतन्त्रम् आरभे। कुण्डलकुटिलगामिनी मण्डलं प्रविश प्रविश। वासुकीपुत्र तिष्ठ तिष्ठ। श्रु श्रु। अहं ते शिरावेधं करिष्यामि। कुत्र कुठारिका? अधुना अस्याः पङ्क्तेः शब्दार्थान् पश्यामः। महान्तम् इत्यत्र महत् इति तकारान्त पुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते। अधिकम् इति अर्थः। विकारम् इत्यत्र विकार इति अकारान्त पुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् कष्टम्। करोति इति अस्मिन् क्रियापदे क्री धातुः लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् उत्पादयति इति भावः। विषतन्त्रम् इत्यत्र विषतन्त्र इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् विषनाशनस्य तन्त्रम्। आरभे इति अस्मिन् क्रियापदे आ उपसर्गः रभ धातुः लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। आरम्भं करोमि इत्यर्थः। कुण्डलकुटिलगामिनी अस्मिन् शब्दे कुण्डलकुटिलगामिनी इति पदविभागः। कुण्डलकुटिलगामिनी इति ईकारान्त स्त्रीलिङ्गशब्दः सम्बोधनप्रथमा विभक्तिः एकवचनं च वर्तते। कुण्डलम् इव वक्रगामिनी इत्यर्थः, अर्थात् हे गणिके। मण्डलम् इत्यत्र मण्डल इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् वृत्तम् अथवा गोल आकारम्। प्रविश इति अस्मिन् क्रियापदे प्र उपसर्गः विश इति धातुः लोट् लकारः मध्यमपुरुषः एकवचनं च वर्तते। प्रवेशं कुरु इत्यर्थः। वासुकीपुत्र इत्यत्र वासुकीपुत्र इति अकारान्त पुल्लिङ्गशब्दः सम्बोधने प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वासुकी नामकस्य सर्पराजस्य पुत्र। तिष्ठ इति क्रियापदम्। अत्र स्था इति धातुः लोट् लकारः मध्यमपुरुषः एकवचनम् अस्ति। विरम इत्यर्थः। श्रु श्रु अर्थात् श्रु श्रु इति ध्वनिविशेषः। अहम् इत्यत्र अस्मद् इति दकारान्त सर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वैद्यः इति भावः। ते इति पदं युष्मद् इति दकारान्तशब्दः षष्ठी विभक्तिः वैकल्पिकं रूपं वर्तते। तव इत्यर्थः, अर्थात् सर्पस्य। शिरावेधम् इत्यत्र शिरावेध इति अकारान्त पुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, नाडी छेदम् इत्यर्थः। करिष्यामि इति अस्मिन् क्रियापदे क्री इति धातुः
लिट्लकारः उत्तमपुरुषः एकवचनम् अस्ति। विधास्यामि इति अर्थः। कुत्र इति अव्ययपदम्, कस्मिन् स्थाने इत्यर्थः। कुठारिका इत्यत्र कुठारिका इति आकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कुठारः अथवा परशुः इति अर्थः। अधुना प्रश्नोत्तराणां माध्यमेन वाक्यस्य भावार्थम् अवगच्छामः। करोति, उत्पादयति इति भावः। किं करोति? विकारं करोति। कीदृशं विकारं करोति? महान्तं विकारं करोति। आरभे अर्थात् आरम्भं करोमि। किम् आरम्भं करोति? विषतन्त्रम् आरम्भं करोति। कः विषतन्त्रम् आरम्भं करोति? वैद्यः विषतन्त्रम् आरम्भं करोति। अत्र कुण्डलकुटलगामिनी इति पदं कस्यै प्रयुक्तम्? अत्र कुण्डलकुटलगामिनी इति पदं वसन्तसेनायै प्रयुक्तम्। वैद्यः वसन्तसेनां कुत्र प्रवेष्टुं वदति? वैद्यः वसन्तसेनां मण्डले प्रवेष्टुं वदति। वैद्यः कम् अवरोधयति? वैद्यः वासुकीपुत्रम् अर्थात् सर्पम् अवरोधयति। करिष्यामि अर्थात् विधास्यामि। कः करिष्यति? वैद्यः करिष्यति। वैद्यः किं करिष्यति? वैद्यः शिरावेधं करिष्यति। वैद्यः कस्य शिरावेधं करिष्यति? वैद्यः सर्पस्य शिरावेधं करिष्यति। सर्पस्य शिरावेधाय किम् आवश्यकम्? सर्पस्य शिरावेधाय कुठारिका आवश्यकी। अग्रिमं संवादं पठामः। गणिका। मूर्खवैद्य अलं परिश्रमेण। वैद्यः पित्तमप्यस्ति। अहं ते पित्तं वातं कफं च नाशयामि। अधुना शब्दार्थान् पश्यामः। मूर्खवैद्य इति उभयत्रापि अकारान्तपुल्लिङ्गशब्दः सम्बोधने प्रथमा विभक्तिः एकवचनं च वर्तते, अर्थात् मूढचिकित्सक इत्यर्थः। अलम् इति निषेधार्थकम् अथवा पर्याप्तार्थकम् अव्ययं वर्तते। परिश्रमेण इत्यत्र परिश्रम इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् प्रयासेन इति। पित्तमप्यस्ति। अस्मिन् शब्दे पित्तम् अपि अस्ति इति त्रीणि पदानि सन्ति। पित्तम् इत्यत्र पित्त इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वायोः उत्पन्नः रोगः उदरेण सम्बद्धानां रोगाणां कारणम्। अपि इति अव्ययपदं वर्तते। भी इति हिन्द्यर्थः। अस्ति इति अस्मिन् क्रियापदे अस इति धातुः लट् लकारः प्रथमपुरुषः एकवचनं च अस्ति। वर्तते इत्यर्थः। अहम् इत्यत्र अस्मद् इति दकारान्त सर्वनाम शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वैद्यः। ते इति एतत् पदं युष्मद् इति दकारान्त सर्वनाम शब्दस्य
षष्ठी विभक्तेः वैकल्पिकं रूपं वर्तते। तव इत्यर्थः अर्थात् गणिकायाः पित्तम् इत्यत्र पित्त इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् पित्तरोगम्। वातम् इत्यत्र वात इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् वायोः उत्पन्नः रोगः इति अर्थः। कफम् इत्यत्र कफ इति अकारान्त नपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् कफरोगम्। च इति अव्ययं वर्तते। और इति हिन्द्यर्थः। नाशयामि इति अस्मिन् क्रियापदे नश इति धातुः लट्लकारः उत्तमपुरुषः एकवचनं च वर्तते। नाशं करोमि इति। इदानीं प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। मूर्खवैद्य अलं परिश्रमेण इति का कं प्रतिवदति? मूर्खवैद्य अलं परिश्रमेण इति गणिका वैद्यं प्रतिवदति। मूर्ख इति संबोधनपदं कस्मै प्रयुक्तं? मूर्ख इति संबोधनपदं वैद्याय प्रयुक्तं। गणिका केन अलं कर्तुं वदति? गणिका परिश्रमेण अलं कर्तुं वदति। अस्ति अर्थात् वर्तते। किम् अस्ति? पित्तम् अस्ति। पित्तम् अपि अस्ति इति कः कां प्रति वदति? पित्तम् अपि अस्ति इति वैद्यः गणिकां प्रति वदति। अहं ते पित्तं वातं कफं च नाशयामि। अस्मिन् वाक्ये अहम् इति पदं कस्मै प्रयुक्तम्? अहं ते पित्तं वातं कफं च नाशयामि। अस्मिन् वाक्ये अहम् इति पदं वैद्याय प्रयुक्तम्। नाशयामि अर्थात् नाशं करोमि। कः नाशयति? वैद्यः नाशयति। वैद्यः किं किं नाशयति? वैद्यः पित्तं वातं कफं च नाशयति। अहं ते पित्तं वातं कफं च नाशयामि। अस्मिन् वाक्ये ते इति पदं कस्यै प्रयुक्तम्? अहं ते पित्तं वातं कफं च नाशयामि। अस्मिन् वाक्ये ते इति पदं गणिकायै प्रयुक्तम्। वैद्यः कस्याः वातं पित्तं कफं च नाशयति? वैद्यः गणिकायाः पित्तं वातं कफं च नाशयति इति। अग्रिमं संवादं पश्यन्तु। रामिलकः भोः क्रियतां यत्नः न खल्वः कृतज्ञा वयम्। वैद्यः गुलिकाः आनयामि। अधुना शब्दार्थान् पश्यामः। भोः इति संबोधनपदं वर्तते, अर्थात् हे वैद्य। क्रियताम् इति अस्मिन् क्रियापदे क्रि इति धातुः कर्मणि लुट् लकारः प्रथमपुरुषः एकवचनं च वर्तते। करोतु इत्यर्थः। यत्नः इत्यत्र यत्न इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। प्रयासः इति अर्थः। न अर्थात् नहि। खल्वक् कृतज्ञा अस्मिन् शब्दे खलु
अकृतज्ञा इति पदद्वयम् अस्ति। खलु इति निश्चयार्थकम् अव्ययं वर्तते, अर्थात अवश्यं ननु अकृतज्ञाः इत्यत्र अकृतज्ञ इति अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। कृतघ्नाः इत्यर्थः। वयम् इत्यत्र अस्मद् इति दकारान्त सर्वनाम शब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् रामिलकः, चेटी, वैद्यः च। गुलिकाः इत्यत्र गुलिका इति आकारान्त स्त्रीलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति, औषधगुलिकाः इत्यर्थः। आनयामि इति अस्मिन् क्रियापदे आङ् उपसर्गः नि इति धातुः लट् लकारः उत्तमपुरुषः एकवचनं च वर्तते। लामि इत्यर्थः। लाता हूँ इति हिन्द्यर्थः। अधुना अस्याः पङ्क्तेः भावार्थं पश्यामः। क्रियताम् अर्थात् करणीयः। कः करणीयः? यत्नः करणीयः। के अकृतज्ञाः न सन्ति? रामिलकः, चेटी, वैद्यः च अकृतज्ञाः न सन्ति। आनयामि अर्थात् आनयनं करोमि। कः आनयति? वैद्यः आनयति। वैद्यः काः आनयति? वैद्यः गुलिकाः आनयति। अग्रिमं संवादं पठामः। यमपुरुषः। भोः भर्त्सितोऽहं यमेन। अधुना शब्दार्थान् पश्यामः। भोः इति सम्बोधनपदं हे इति। भर्त्सितोऽहम् इत्यत्र भर्त्सितः अहम् इति विच्छेदः। भर्त्सितः इत्यत्र भर्त्स् इति धातुः क्ता प्रत्ययः। भर्त्सित अकारान्त पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते। तर्जितः इत्यर्थः। अहम् इत्यत्र अस्मद् इति धकारान्त सर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् यमपुरुषः। यमेन इत्यत्र यम इति अकारान्त पुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। यमराजेन इति अर्थः। अत्र भर्त्सितः इति पदं यमपुरुषस्य विशेषणम् अस्ति। यमपुरुषः इति च विशेष्यं वर्तते। अधुना अस्य भावार्थं जानीमः। भर्त्सितः अर्थात् तर्जितः। कः भर्त्सितः? अहम् अर्थात् यमपुरुषः भर्त्सितः। यमपुरुषः केन भर्त्सितः? यमपुरुषः यमेन भर्त्सितः। वाक्ये अहम् इति पदं कस्मै प्रयुक्तम्? वाक्ये अहम् इति पदं यमपुरुषाय प्रयुक्तम्। यमेन कः भर्त्सितः? यमेन यमपुरुषः भर्त्सितः। भर्त्सितः इति विशेषणपदस्य विशेष्यपदं किम् अस्ति? भर्त्सितः इति विशेषणपदस्य विशेष्यपदं यमपुरुषः वर्तते। यमराजेन किं कथितम् इति अग्रे यमपुरुषः वदति। न सा वसन्तसेनेयं क्षिप्रं तत्रैव नीयताम् अन्या वसन्तसेना या क्षीणायुस्तामिहानय।
आदौ अस्य पदच्छेदं कुर्मः। न सा वसन्तसेना इयं क्षिप्रं तत्र एव नीयताम् अन्या वसन्तसेना या क्षीण आयुः ताम् इह आनय। इदानीम् अस्य श्लोकस्य अन्वयं पश्यन्तु। इयं सा वसन्तसेना न अस्ति, क्षिप्रम् एव तत्र अर्थात् पृथ्वीलोके नीयताम् या क्षीणायुः अन्या वसन्तसेना अस्ति ताम् इह अर्थात् यमलोकम् आनय। अधुना अस्य श्लोकस्य शब्दार्थान् पश्यामः। इयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनं वर्तते, एषा इत्यर्थः। सा इत्यत्र तद इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् वसन्तसेना। वसन्तसेना इत्यत्र वसन्तसेना इति आकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् वसन्तसेना गणिका। न इति अव्ययपदम् अस्ति, नहि इत्यर्थः। क्षिप्रम् इति अव्ययपदं शीघ्रम् इति अर्थः। एव इति निश्चयार्थबोधकम् अव्ययम्, तत्र इति स्थानबोधकम् अव्ययपदम् अस्ति। तस्मिन् स्थाने इति अर्थः, अर्थात् पृथ्वीलोके। नीयताम् इति अस्मिन् क्रियापदे नी इति धातुः कर्मणि लोट् लकारः प्रथमपुरुषः एकवचनं च वर्तते, नयतु इत्यर्थः। या इत्यत्र यद इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वसन्तसेना। क्षीणायुस्तामिहानय अस्मिन् पदे क्षीण आयुः ताम् इह आनय इति चत्वारि पदानि सन्ति। क्षीणायुः इत्यत्र क्षीणायुस् इति सकारान्तविशेषणवाचकशब्दः स्त्रीलिङ्गं द्वितीया विभक्तिः एकवचनं वर्तते। यस्याः आयुः समाप्तम् अभवत् सा नष्टायुः इत्यर्थः। अन्या इत्यत्र अन्या इति आकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति, अपरा इत्यर्थः। ताम् इत्यत्र तद इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् वसन्तसेनाम्। इह इति स्थानबोधकम् अव्ययपदम्, अत्र इत्यर्थः, अर्थात् यमलोके आनय इति अस्मिन् क्रियापदे आ इति उपसर्गः, नी इति धातुः लोट् लकारः मध्यमपुरुषः एकवचनम् अस्ति। आनयनं कुरु इति। अस्मिन् श्लोके इयं सा या अन्या ताम् क्षीणायुः इति एतानि पदानि वसन्तसेना इति पदस्य विशेषणपदानि सन्ति। वसन्तसेना इति च विशेष्यपदम् अस्ति। इदानीम् अस्य भावं जानीमः।
या वसन्तसेना यमलोके आनेतव्या आसीत्, एषा सा वसन्तसेना नास्ति। अतः शीघ्रं पृथ्वीलोकं गच्छतु। यस्याः वसन्तसेनायाः आयुः समाप्तं जातं, ताम् एव यमलोकम् आनयतु। इदानीं प्रश्नोत्तराणां माध्यमेन भावं जानीमः। नीयताम् अर्थात् नयतु अथवा नेतव्या। का नेतव्या? वसन्तसेना नेतव्या। वसन्तसेना कथं नेतव्या? वसन्तसेना क्षिप्रम् अर्थात् शीघ्रं नेतव्या। वसन्तसेना कुत्र क्षिप्रं नेतव्या? वसन्तसेना तत्रैव अर्थात् पृथ्वीलोकम् क्षिप्रं नेतव्या। किमर्थं वसन्तसेना क्षिप्रं पृथ्वीलोकं प्रति नेतव्या? इयं सा वसन्तसेना न अस्ति, अतः क्षिप्रं पृथ्वीलोकं प्रति नेतव्या। कीदृशी वसन्तसेना यमलोकं प्रति आनेतव्या? यस्याः वसन्तसेनायाः आयुः क्षीणं जातं, सा वसन्तसेना यमलोकं प्रति आनेतव्या। मित्राणि, यमपुरुषः अग्रे किं कृतवान् इति पाठस्य अग्रिमे भागे पठिष्यामः। एतावता अस्माभिः तृतीयपाठस्य द्वितीयः भागः पठितः। पाठस्य अग्रिमे भागे पुनः मिलामः। धन्यवादः।